శ్రీ మహాగణాధిపతయే నమః శ్రీ మహాసరస్వత్యై నమః శ్రీ గురుభ్యో నమః హరి ఓం ఓం దేవీం వాచమజనేంద్ర దేవాస్తాం విశ్వరూపాః పశవో వదంతి సానో మంద్రేశమూర్జన్దహానాధేనురుమాకస్మాన్భృష్టుదైదు అయం ముహూర్తః శుభముహూర్తోऽस्तु యశివో నామరూపాభ్యాం యా దేవీ సర్వమంగళాదయోః సంస్మరణాత్ పుంసాం ధర్వతో జయమంగళం శుక్లాంబరధరం దేవం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే తదేవ లగ్నం సుదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దేవం దే లక్ష్మీపదేంఘ్రీకుస్వరామి సర్వమంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవి నారాయణి నమోస్తుతే విఘ్నేశవిధమార్తాడచంద్రేంద్రోపేంద్రవందితా నమో గణపతేభ్యం బ్రహ్మాణం బ్రహ్మణస్పతే నీహారశైలరాజేంద్రజానందోద్భవకారణం విఘ్నాంధకారమార్తాండం విఘ్నరాజం నమామ్యహం శ్రీ మహాగణాధిపతయే నమః श्री उमामहेश्वराभ्यां नमः श्री लक्ष्मीनारायणाभ्यां नमः श्री वाणीहिरण्यगर्भाभ्यां नमः श्री शचीपुरन्दराभ्यां नमः श्री अरुन्धती वशिष्ठाभ्यां नमः श्री महाभाजपतेभ्यो नमः श्री गुरुचरणारविन्दाभ्यां नमः सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो वेदविद्भ्यो नमो नमः आजम्य प्राणानाजम्य संवृक्षाल्य नमः शम्भवे तमयो भवे च स्वाहा नमः शङ्कराय महेश्वराय स्वाहा नमः शिवाय च शिवतराय स्वाहा शाश्वताय नमः शिवाय नमः स्थानवे नमः भवानीपदे नमः भूतीशाय नमः त्रिपुरान्तकाय नमः त्रिनेनाय नमः श्रीकण्ठाय नमः कालान्तकाय नमः शर्वाय नमः उग्राय नमः भवाय नमः वर्गाय नमः भीमाय नमः जगदान्नाथाय नमः क्षयाय नमः श्रीनिधे नमः रुद्राय नमः महेश्वराय नमः ईश्वराय नमः महादेवाय नमः उत्तिष्ठन्तो भूतपशाचाः एते भूमिभारकाः एतेषामविरोधेन ब्रह्मकर्मसमारभेत् प्राणायामे विनियोगः ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ओं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमापोर्ज्योतिरुषामृतं ब्रह्मभूर्भुवस्सुवरों मम अनुकोण्णंदरू यजमानस्य उपात्ता समस्त दुर्दक्षयद्वारा श्री परमेश्वर उद्दिश्य श्री परमेश्वर प्रीत्यर्थं शुभाभ्यां शुभे शोभने मुहूर्ते महाशंभोराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीय प्रार्थे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलमहाक्षेत्रे यागमण्डपे श्रीगंगाभ्रमराम्बासमेत मल्लिकार्जुनस्वामिदेवता चण्डीश्वरस्वामिदेवता सन्निधौ अस्मिन् वर्तमानेन व्यावहारिकदान्द्रमाणेन स्वस्ति श्री शार्वरनाम संवत्सरे दक्षिणायने वर्षऋतौ भाद्रपदमासे कृष्णपक्षे एकादश्यां वासरः वासरस्तु भानुवासरे शुभनक्षत्रे शुभयोगे शुभकरणे मंगलविशेषविशिष्टायां शुभतिथौ यजमानस्य श्रीमान् श्रीमतः ముందుగా రుద్రహోమం చేసుకునేటువంటి దాతల యొక్క గోత్రనామాలు ओं वत्सगोत्रोद्भवस्य मनीषनामधेयस्य ज्योतिनामधेयवत्याः सत्यनारायणनामधेयस्य गौरवनामधेयस्य सह कुटुम्बानां पगिडिपालगोत्रोद्भवस्य लक्ष्मीनरसम्मनामधेयवत्याः कृष्णारेड्डिनामधेयस्य सह कुटुम्बानां मुदुनोल्लगोत्रोद्भवस्य अच्चिरेड्डिनामधेयस्य श्रीलक्ष्मीनामधेयवत्याः सह कुटुम्बानां ఇప్పుడు మృత్యుంజయ హోమం యొక్క దాతల యొక్క గోత్రనామాలు गौतमसगोत्रोद्भवस्य वेङ्कटरमणारावनामधेयस्य सुधानामधेयवत्याः सह कुटुम्बानां शाण्डिल्यसगोत्रोद्भवस्य हरिवेङ्कटसुब्बालक्ष्मीनामधेयस्य सह कुटुम्बानां वेलिजनोलगोत्रोद्भवस्य शिवचैतन्यनामधेयवत्याः नर्मदानामधेयस्य सह कुटुम्बानां गौतमगोत्रोद्भवस्य हरिरामबालसुब्रह्मण्यनामधेयस्य अपर्णनामधेयवत्याः निवासनामधेयस्य विवान्नामधेयस्य आधर्वनामधेयस्य सह कुटुम्बानां मार्कण्डेयगोत्रोद्भवस्य रामकृष्णनामधेयस्य झान्सीराणीनामधेयवत्याः लास्यकार्तिकनामधेयस्य सह कुटुम्बानां लास्यकार्तिकनामधेयस्य रमणम्मनामधेयवत्याः सह कुटुम्बानां शुशालगोत्रोद्भवस्य शिवकुमारनामधेयस्य सह कुटुम्बानां कौशिकसगोत्रोद्भवस्य मल्लिकार्जुनशर्मनामधेयस्य शुभश्रीनामधेयवत्याः रत्नसत्यसुनीतानामधेयवत्याः रम्यमानसा ईश्वरीनामधेयवत्याः सह कुटुम्बानां षटमर्शनगोत्रोद्भवस्य हरिप्रसादरावनामधेयस्य ललितानामधेयवत्याः श्रीनिवासुरनामधेयस्य प्रसन्नलक्ष्मीनामधेयस्य निखिलेश तेजनामधेयस्य सह कुटुम्बानां कौण्डिन्यसगोत्रोद्भवस्य राधाकृष्णमूर्तिनामधेयस्य पार्वतीनामधेयवत्याः वेङ्कटलीलामोहनरावनामधेयस्य सौजन्यनामधेयवत्याः वेङ्कटनागेश्वरम्मनामधेयस्य सह कुटुम्बानाम् अस्माकम् अनुकोण्णंदरू सह कुटुम्बानां सपुत्रेवोत्रकाणां सबान्धवानां सपरिवाराणां क्षेमस्थैर्यधैर्य विजय भय आयुरारोग्यैश्वर्यावृत्त्यर्थं धर्मार्थकाम्यमोक्षचतुर्विधपुरुषार्थसिद्ध्यर्थं मनोवाञ्छाबलसिद्ध्यर्थं राजद्वारे राजमुखे सर्वदा दिग्विदाबलसिद्ध्यर्थं यजमानस्य सह कुटुम्बानां सम्पूर्ण आरोग्यदाबलसिद्धिद्वारा
कर्कटीकृमिरोगनिवारणार्थम् अपमृत्युकण्डदोषव्याधिपीडानिवारणार्थं महामृत्युञ्जयदेवता सम्पूर्णानुग्रहप्रसादसिद्ध्यर्थं क्षिप्रमेव यजमानस्य मनस्सङ्कल्पसिद्ध्यर्थं ये ग्रहाः अरिष्टस्थानेषु स्थिताः तेभ्यः स्वप्रकाशमान अतिशयशुभ एकादशस्थानफलावाप्यर्थम् आदित्यात्मक श्रीरुद्रदेवतानुग्रहप्रसादसिद्ध्यर्थं श्रीगङ्गाभ्रमराम्बा समेत मल्लिकार्जुनस्वामिदेवता संपूर्ण अनुग्रहकटाक्षसिद्ध्यर्थं रुद्रहवनसहित महामृत्युञ्जय हवनाख्ये कर्मणे आदौ जिन्नेश्वराज्ञा जिन्नेश्वरपूजां च करिष्ये आदौ निर्विघ्नेन प्रथमावाप्यर्थं श्रीमहागणाधिपतिपूजां च करिष्ये तदङ्गकलशाराधनं करिष्ये कलशङ्गन्धपुष्पाक्षतैरभ्यर्च्य ईशानकलशस्याग्रे पूर्वे तत्प्रशस्ता घोरो दक्षिणेषु ज्योजातस्तु पश्चिमे उत्तरे वामदेवस्य मध्ये च परमशिवहादौ भागे पराशक्तिविश्वोद्भासकारणे सद्रूपं कलशाकारं चिद्रूपं कलशच्युतिः मध्यस्थ जलमानन्दरूपं साक्षाश्वात्मकं तत्र स्थलमुत्कृष्टं भवदेर्धोत्तमोत्तमं चिदानन्दसंसाक्षा शिवरूपमितिस्मृतम् ओम आपो वायुगुं सर्वं विश्वाभूतान्यावः प्राणावावः पशव आपो नमापोमृतमापः सम्राडापो विराडापस्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो योगुष्यापो सत्यमापः सर्वा देवता आपो भूर्भुवस्वरापवों गंगे जमुने च विष्णे गोदावरी श्री नर्मदे सिन्धुकावजलेऽस्मिन् सन्निधिं कुरु आयान्तगणपतिपूजार्थं दुर्दक्षेकारकाः कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष्य देवम् आत्मानं सम्प्रोक्ष्य ओम असुनीदेमरस्माचक्षुः प्रणप्राणमिहनो देहि भोगं जोक्पश्येम सूर्यमुच्चरन्दमनमदेमणयान स्वस्ति अमृतं वै प्राणामृतमावः प्राणानेव यथास्थानवः वैदे स्वामिन्न सर्वजगन्नाथ यावत् पूजावसानकं दात्मरीभावेण बिम्बेऽस्मिन् सन्निधिं कुरु स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव अवकुण्डितो भव प्रसीद प्रसीदा स्थिरासनं गुरु ओं गणानां त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनं श्रीमहागणाधिपतये नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि सुवर्णरत्नखचितः हेमसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धात्मनीं समर्पयामि स्नपयामि ओं महापोष्ठामयो भोस्तान ऊर्जेधातना महेरणाय जक्तिसे यो वश्वतमोरधस्तस्य भाजे देहनः उषधीर्विमादरः तस्मारङ्गमापवयस्य क्षयाय जन्मधा आपो जनेधातनः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धात्मनीं समर्पयामि अभिवस्त्राशुभसनान्यर्षाभिधेनो सुदुघाः पूयमानः अभिचन्द्राभर्तवेनो हरण्याभ्यत्मानधुनो देवसोम वस्त्राढ्योक्षदान् समर्पयामि यज्ञोपवेदं परमं पवित्रं प्रजापतेर्यत्सहजं परस्तादु आयुष्यमग्र्यं मृतमुञ्च शुभ्रं यज्ञोपवेदं बलमस्तु तेजः उपवेदार्थोक्षदान् समर्पयामि गन्धद्वारान्दुराधरशानित्यपुष्टाङ्गरीषिणीं ईश्वरीं सर्वभूतानान्दामहोपह्वये श्रियं श्रीगन्धान् धारयामि आजनेते पराजने दूर्वारोहन्तु पुष्पिणीः हृदाश्च पुण्डरीकान् समुद्रस्य गृहाय मे अलङ्करणार्थम् आभरणात् हरिद्रां कुङ्कुमविलेपनान् समर्पयामि अक्षतैः पुष्पैः पूजयामि ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णिकाय नमः ओं लम्बोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं गणाधिपाय नमः ओं धूमकेतवे नमः ओं गणाध्यक्षाय नमः ओं फालचन्द्राय नमः ओं गजाननाय नमः ओं वक्रतुण्डाय नमः ओं शूर्पकर्णाय नमः ओं हेरम्बाय नमः ओं स्कन्दपूर्वजाय नमः ओं सर्वसिद्धिप्रदायकाय नमः श्रीमहागणाधिपतये नमो नमः नानाविधपरिमलपत्रपुष्पाक्षदानि समर्पयामि धूपं वनस्पतिर्भवेद्दिव्ये नानागन्धेषु संविदः आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाग्रापयामि साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपानन्तरं शुद्ध आचमनीयं समर्पयामि नैवेद्यं भोर्भवस्वः सतर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् सत्यं वर्तेन बर्हिञ्जामे मृतमस्तो मृतोपास्तरणं श्रीमहागणाधिपतये नमः नारिकेलसहितकदलीफलान् निवेदयामि ओं प्राणाय स्वाहा वमानाय स्वाहा व्यानाय स्वाहा वमदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा मध्ये मध्ये अमृतमानि समर्पयामि अमृतापितानहुत्रापोजनं समर्पयामि हस्तो प्रक्षालयं वादो प्रक्षालयं मुखे शुद्धाचमनीं समर्पयामि ताम्बूलं समर्पयामि नीराजनम् ओं हिरण्यपात्रं मधोः पूर्णं ददाति मधव्योसानेति एकदा ब्रह्मणमुपहरति एकधैवेजमानायस्तेजो दधाति कर्पूरानन्दनीराजनं दर्शयामि नीराजनानन्तरं शुद्धाचमनीं समर्पयामि नमः पार्वतीपतये हर हर महादेव हर सुमुखश्चेकदन्तश्च कपिलो गजकर्णिकः लम्बोदरश्च विकटोऽघ्नराजो गणाधिपः धूमकेतुगणाधिकृपान्द्रो गजाननः वक्रतुण्डः शूर्पकर्णो हेरम्बः स्कन्दपूर्वजः षोडशैतानि यः पठेत् शृणुयादपि विद्यारम्भे वाहिजप्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तश्रीयाते नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तुलम्बोदराय एकदन्ताय
विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। तव पादारविन्दयोः वेदोक्त सुवर्णदिव्यमन्त्रपुष्पाञ्जलिं समर्पयामि। मनसा आत्मप्रदक्षिणमस्कारान् समर्पयामि। यस्य स्मृत्यादनामोक्त्यव पूजाक्रियादिषु न्यूनं सम्पूर्णताय नमश्चितं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपायत् पूज्यं मया देवा परिपूर्णं तस्तेनया ध्यानावाहनादि श्रीमहागणाधिपति षोडशोपचारपूजया भगवान् सर्वात्मकः श्रीमहागणाधिपति सुप्रीता सुप्रसन्ना वरदा भवन्तु। सर्वं श्रीपरमेश्वरार्पणमस्तु। महागणाधिपतिप्रसादं यजमानस्य शिरसा गृह्णामि। सहस्रपरमादेवी शतमूला शताङ्कुरा सर्वगो हरतु मे पापं दूर्वादुष्वप्ननाशनि। महागणाधिपनुग्रहप्रसादसिद्धिरस्तु। यज्ञेन यज्ञमेन देवास्तानि धर्माणि प्रथमान्यासन् तेह नागं महिमानस्सन्देत्र पूर्वे साध्याः सन्ति देवाः। गणपतिं यथास्थानं प्रवेशयामि। पूजाकाले पुनरागमनाय च पूर्वोक्तेवङ्गनिष्ठायां शुभतिथौ पूर्वसङ्कल्पप्रकारेण रुद्रहवनसहित महामृत्युञ्जयहवनाख्ये कर्मणि आदौ चण्डीश्वराग्नया चण्डीश्वरपूजां च करिष्ये। ॐ तत्पुरुषाय विद्महे त्रिशूलधराय धीमहि तन्नः चण्डीश्वर प्रचोदयात्। चण्डीश्वराय नमः ध्यायामि आवाहयामि आसनं समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे शुद्धाचमनीं समर्पयामि। स्नपयामि। ॐ मा भोष्ठामि स्थानूर्जेधातनामहेरणाय जक्तिसे योवश्वतमोर्धस्तस्य भाजयदेहनः उषतीर्वमातरः तस्मारङ्गमामवयस्य क्षया जन्मधा आपो जनेधातनः। शुद्धोदकस्नानं समर्पयामि। स्नानानन्तरं शुद्धाचमनीं समर्पयामि। वस्त्रार्धोक्षतान् समर्पयामि। उपवेदार्थं पुष्पाक्षतान् समर्पयामि। श्रीगन्धान् धारयामि। अलङ्करणार्थम् आभरणार्थं हरिद्रां कुङ्कुमविलेपनानि समर्पयामि। अक्षतैः पुष्पैः पूजयामि। ॐ चण्डाय नमः। ॐ प्रचण्डाय नमः। ॐ वीरचण्डाय नमः। ॐ रुद्रभद्राय नमः। ॐ प्रमथगणमुख्यसेविताय नमः। ॐ शिवपादसेवादुरन्धराय नमः। शनीश्वरस्वामिदेवताभ्यो नमः। नानाविधपरिमलपत्रपुष्पाक्षतानि समर्पयामि। धूपमाग्रापयामि। धूरसि दूरदूरं दन्धूर्वदन्योऽस्मान् दूरसतिं धूर्वयं वयं धूर्वामः। धूपमाग्रापयामि। दीपं दर्शयामि। धूपदीपानन्तरं शुद्धाचमनीं समर्पयामि। नैवेद्यं भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। शनीश्वराय नमः। दध्यन्न निवेदयामि। ओम प्राणाय स्वाहा वानाय स्वाहा व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा। मध्ये मध्ये मृदुमानं समर्पयामि। हस्तो प्रक्षालयामि। पादौ प्रक्षालयामि। गृहे शुद्धाचमनीं समर्पयामि। ताम्बूलार्धेक्षदानं समर्पयामि। नीराजनम् ओम घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते स्तुरुद्ररूपेभ्यः। कर्पूरानन्दनीराजनन्द्रश्यामनीराजनानन्दं शुद्धाचमनीं समर्पयामि। नमः पार्वतीपतये हर हर महादेव हर। ओम तत्पुरुषाय विद्महे त्रिशूलधराय धीमहि तन्नः चण्डीश्वर प्रचोदयात्। ईशानस्वविद्यानामीश्वरस्वरूभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे स्तुता शिवो। मन्त्रपुष्पाञ्जलिं समर्पयामि। मनसा आत्मप्रदक्षिणमस्कारान् समर्पयामि। अनेन चण्डीश्वरपूजेन भगवान् सर्वात्मकः। एतत्फलं श्रीचण्डीश्वरस्वामिदेवता सुप्रीता सुप्रसन्ना वरदा भवन्तु। सर्वं श्रीपरमेश्वरार्पणमस्तु। यजमानस्य चण्डीश्वरस्वामिदेवता सम्पूर्णानुग्रहकटाक्षसिद्धिरस्तु। ओम श्री गुरुभ्यो नमः। हरि ओम। पूर्वोक्तेवं निष्ठायां शोधथो श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थं पूर्वसङ्कल्पप्रकारेण यजमानस्य सहकुटुम्बानां क्षेमस्थैर्यधैर्यविजयभय आयुरारोग्यैश्वर्यावृद्ध्यर्थम् अपमृत्युगण्डदोषव्याधिपीडानिवारणार्थं महामृत्युदेवतानुग्रहप्रसादसिद्ध्यर्थं यजमानस्य व्यापारे व्यवहारे दिनदिनाभिवृद्धिसिद्ध्यर्थं सर्वशत्रुनिवारणार्थं यजमानस्य क्षिप्रमेव मनस्सङ्कल्पसिद्ध्यर्थं सहकुटुम्बानां सम्पूर्ण आयुष्याभिवृद्ध्यर्थम् आदित्यात्मक श्रीरुद्रदेवतानुग्रहप्रसादसिद्धिद्वारा गंगापार्वती भ्रमराम्बा समेत मल्लिकार्जुनस्वामिदेवतानुग्रहप्रसादसिद्ध्यर्थं यथाशक्ति रुद्रहवनसहित महामृत्युञ्जयहवनाख्यं कर्म करिष्ये। ओम गणानां त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिः శ్రీధాతనకృత్సాహ। మీరందరూ కూడా ఈ హోమం అయ్యేంత వరకు మనస్సులో ఓం నమః శివాయ అనే జపం చేసుకుంటూ ఉండండి. ఓం ఓం గణానాం త్వా గణపతిగో హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదాన్ శృण्वन्नोतिभिः శ్రీధాతనకృత్సాహ। ओं गणानां त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिः శ్రీధాతనకృత్సాహ। ओं गणानां त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिः శ్రీధాతనకృత్సాహ। ओं गणानां त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिः శ్రీధాతనకృత్సాహ। ओं गणानां त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोतिभिः శ్రీధాతనకృత్साह।
ओं गणानान्त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां स्वाहा ओं गणानान्त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्तथा स्वाहा ओं गणानान्त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्तथा स्वाहा ओं गणानान्त्वा गणपतिगो हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्तथा स्वाहा महागणाधिपतय इदन्नमम पूर्वोक्तेवंगणविष्ठायां शुभतिथो रुद्रहवनाख्यं कर्म करिष्ये ओमस्य श्रीरुद्रस्य प्रश्नस्य अघोरतिः अनुष्ठुप्छन्दः शङ्करशनमूर्तिस्वरूपो योधावादित्यः परमरुहस्य रुद्रो देवता अग्निकर्मेष्टकायागो रुद्रहवनेन योगः सकलश्रीरुद्राध्यायस्य श्रीरुद्रो देवता एका गायत्री छन्दः तिस्रो नष्टभुस्तिस्रः पङ्कजः सप्ताष्टभो द्वेजगत्यो परमेश्वरऋषिः श्रीगङ्गाभ्रमराम्बा समेत मल्लिकार्जुनस्वामिदेवता प्रीत्यर्थे यजमानस्य सङ्कल्पसिद्ध्यर्थे हवनेन योगः अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मासात्मने मध्यमाभ्यां नमः निरूढवशम्नात्मने नामकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठकाभ्यां नमः सर्वयज्ञकर्तात्मने करतलकरपुष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने हृदये स्वाहा चातुर्मासात्मने जिघाय वषुडु निरूढवशम्नात्मने कवदायुं ज्योतिष्ठोमात्मने नेत्रत्रयाय वषुडु सर्वयज्ञकर्तात्मने हस्ताय फटु भूर्भुवस्वरदिग्बन्धः ध्यानम् आपातालनभस्तानभुवन ब्रह्मा नमामि स्मरज्योतिष्पाटिकलिङ्गमौलिवलसत्पूर्णेन्दमान्नामृतैः अस्तोकाब्दलोकमेशमनशो रुद्रा नमः काञ्चपन्ध्याय दीप्सितसिद्धये ध्रुवदोप्रोपसिञ्जयेत्शिवं ब्रह्माण्डं व्याप्तदेः भसदेह मरुजा भासमाना भुषङ्गैः कण्ठे कालाः कवर्ताः कलितशशिकलाः छन्नकोदण्डहस्ताः दक्षारुद्राक्षमाला स्वललितविषः शाम्भवामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितभुवानप्रैच्छन्दुसौख्यं शम्भवे नमः स्वाहा ओं नमो भगवते रुद्राय नमः स्वाहा ओं नमस्ते रुद्रमन्यवदोदेशवे नमः नमस्ते सुधन्मने बाहुभ्यामदे नमः स्वाहा या देशुष्वदमाशम्बभूवदेदनुः शिवासर्व्याया तदयानोटमणे स्वाहा या देर्तिशिवातनोर्घोरापापकाशिनी तयानस्तनुमासिन्दमया गृहन्तामिजागसी स्वाहा यामिशुङ्गृहन्दहस्ते विभरिशस्तवे शिवाङ्गृततां गुरुमाहिकुंसि पुरुषन्दक स्वाहा शिवेन वदसात्तागृहाच्छावदांसि धानः सर्वमिज्जगदैक्ष्मोधमनास स्वाहा अध्यवादस्य वक्ता प्रथमो दैव्यभिषुको ऐकस्य सर्वान् जम्भैन् सर्वाश्च धान्यस्वाहा असोव्यस्ताम्रो अरुणदो भरुस्सुमङ्गलः ये चेमाको रुद्राभितो दक्षुषदातः कृशोभि शाकुंहेडीमहे स्वाहा असोव्यवसर्पतनीलग्रीवो विलोहितः उदयनं गोपादुषन्नदुषन्नधार्यः उदयनं विश्वाभूतानस्वामयान् स्वाहा नमोऽस्तु नीलग्रीवादहस्राक्षाय मीडुषे अथोयस्त्वानोहन्देभ्यो करणं स्वाहा प्रमुञ्जधन्मभयोराट्नियोर्जाम्याश्च देहस्तैषवः परादा भगवः स्वाहा अवदत्सनस्तुमधस्रा कृषदेशदे निषेधिल्यानामुखाजवनस्मना भवस्वाहा विद्यन्धनस्कपर्जनभिल्योबाणवागुमुता अनेशन्नशेषवावृषनिशङ्करिस्वाहा याते हेद्रमेढस्तमहस्ते बुभूते धनुहोदयास्मान् विश्वदस्तोमेष्टमयावर्भज स्वाहा नमस्ते स्वायुधायानाथाय धृष्टवे उभाभ्यामदे नमो बाहुभ्यां तमधन्मने स्वाहा परिते धन्मनो हेदरस्मान्मणक् विश्वतः अथो यशुदस्तवारे स्थिते हृक् स्वाहा नमो हिरण्यवाहवेधे नान्यध्यान्मते स्वाहा नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनामते स्वाहा नमः सस्पिञ्जनाद्विषेमते रथीनामते स्वाहा नमो व्याधनेन्नामते स्वाहा नमो हरिकेशायोपविदने पुष्टानामते स्वाहा नमो भवस्य हेत्यजगदामते स्वाहा नमो रुद्राय ददामिने क्षेत्राणामते स्वाहा नमो सूदाय हञ्जायवनानामते स्वाहा नमो रोहिताय स्पदे वृक्षाणामते स्वाहा नमो मन्त्रे वाणिजाय वृक्षाणामते स्वाहा नमो भवन्तये वारुषाय हृदीनामते स्वाहा नमो उच्चैर्घोषाय कन्ने देवतीनामते स्वाहा नमः कृष्णवेदाय धावते सप्तनामते स्वाहा नमः सहमानाय व्याधनीनामते स्वाहा नमः कुकुभाणिशङ्गिने श्चेनानामते स्वाहा नमो निशङ्गिनेश्वरपदे तस्करानामते स्वाहा नमो वञ्जते प्रवञ्जते स्तायुनामते स्वाहा नमो निजैरवे प्रजरायारण्यानामते स्वाहा नमः श्रुकाविद्भ्यो जिघागुंसद्भ्योमष्टनामते स्वाहा नमो समद्भ्यो नक्तञ्जनभ्यो प्रकृन्दानामते स्वाहा नमो उष्णीशिने कृजराकुञ्जानामते स्वाहा अमैषुमभ्यो धन्वाभ्यो नमः स्वाहा अमाधन्वानेभ्यः प्रतिधानेभ्यो नमः स्वाहा अमाच्छद्भ्यो विद्युद्भ्यो नमः स्वाहा नमोऽस्तिभ्यो विद्युद्भ्यो नमः स्वाहा अमासीनेभ्यश्च जानेभ्यो नमः स्वाहा नमस्तोभ्यो दाग्रभ्यो नमः स्वाहा नमस्तिष्ठभ्यो दामभ्यो नमः स्वाहा नमस्सभाभ्यः समापतिभ्यो नमः स्वाहा नमो अश्वेभ्यो अश्वभ्यो नमः स्वाहा नमः विध्यन्तेभ्यो नमः स्वाहा नमो गणाभ्यस्त्रुकुमहदेभ्यो नमः स्वाहा नमो वृक्षेभ्यो वृक्षपतिभ्यो नमः स्वाहा
नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः स्वाहा नमो गणेभ्यो गणपतिभ्यश्च वो नमः स्वाहा नमो विरूपेभ्यो स्वरूपेभ्यश्च वो नमः स्वाहा नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमः स्वाहा नमो रथिभ्यो रथेभ्यश्च वो नमः स्वाहा नमो रथेभ्यो रथपतिभ्यश्च वो नमः स्वाहा नमः सेनाभ्यः सेनानिभ्यश्च वो नमः स्वाहा नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमः स्वाहा नमस्तक्षभ्यर्थकारेभ्यश्च वो नमः स्वाहा नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः स्वाहा नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमः स्वाहा नमः ईशुगुरुभ्यो धन्मगर्भ्यश्च वो नमः स्वाहा नमो मृगयुभ्यः स्वनिभ्यश्च वो नमः स्वाहा नमः अश्वाभ्यः पशुपतिभ्यश्च वो नमः स्वाहा नमो भवाज रुद्राज स्वाहा नमः शर्वाज पशुपतये स्वाहा नमो नीलगिरिवाज दिगण्ठाज स्वाहा नमः कवर्धने च वियुक्तकेशाज स्वाहा नमः सहस्राक्षाय शरधन्मने स्वाहा नमो गिरिशाज विष्टाज स्वाहा नमो मेढिस्तमाय यशमते स्वाहा नमो ह्रस्वाज वामनाज स्वाहा नमो बृहदेज परिशीषाज स्वाहा नमो वृद्धाज समर्थने स्वाहा नमो क्रियाज प्रथमाज स्वाहा नमः आशवेजाज राज स्वाहा नमः शीघ्रियाज शीभ्याज स्वाहा नमः ऊर्म्याज वस्वन्याज स्वाहा नमः स्रोतस्याज दीप्याज स्वाहा नमो ज्येष्ठाज कनिष्ठाज स्वाहा नमः पूर्वजाज व्रजाज स्वाहा नमो मध्यमाजामकल्भाज स्वाहा नमो जघन्याज बुद्धियाज स्वाहा नमः सौभ्याज पदहर्याज स्वाहा नमो याम्याज क्षेम्याज स्वाहा नमो उर्वर्याज घल्याज स्वाहा नमः श्लोक्याज अवधान्याज स्वाहा नमो वन्याज कक्षाज स्वाहा नमः श्रवाज प्रतिश्रवाज स्वाहा नमः आश्रयनाज हृदाज स्वाहा नमः शूराज अभिन्नतेज स्वाहा नमो वर्मिनेज वरोधनेज स्वाहा नमो बिल्विनेज वजनेज स्वाहा नमः श्रुताय च श्रुतसेनाय स्वाहा नमो दुन्दुभ्याज आहनन्याज स्वाहा नमो धट्टमेज प्रमुषाज स्वाहा नमो दूताज प्रहिताज स्वाहा नमो निषङ्गनेज सुधमतेज स्वाहा नमः स्तीर्ष्णेह मेजाधनेज स्वाहा नमः स्वायुधाज धन्मनेज स्वाहा नमः श्रुत्याज पथ्याज स्वाहा नमः काट्याज नीप्याज स्वाहा नमः सूद्याज रस्याज स्वाहा नमो नाद्याज वैशन्ताज स्वाहा नमः कूप्याज वट्याज स्वाहा नमो वर्ष्याज वर्षाज स्वाहा नमो मेघ्याज उद्युत्याज स्वाहा नमो ईध्याजारप्याज स्वाहा नमो वात्याज रेश्म्याज स्वाहा नमो वास्तव्याज वास्तवाज स्वाहा नमः सोमाज रुद्राज स्वाहा नमः ताम्राज अरुणाज स्वाहा नमः शङ्गाज पशुपतये स्वाहा नमो उग्राज भीमाज स्वाहा नमो अग्रेवधाज दूरेवधाज स्वाहा नमो हन्द्रेज हनीयः स्वाहा नमो वृक्षेभ्यो हरिकेशेभ्यः स्वाहा नमस्ताराय स्वाहा नमः शम्भवे तमयोभवे स्वाहा नमः शङ्कराज महेश्वराज स्वाहा नमः शिवाय च शिवतराज स्वाहा नमः तीर्थाज गुल्याज स्वाहा नमः पार्याज वार्याज स्वाहा नमः प्रतरणाय ज्योत्रणाय स्वाहा नमः दार्याज लात्याज स्वाहा नमः शिष्प्याज फेन्याज स्वाहा नमः सिकत्याज प्रवाक्याज स्वाहा नमः इरण्याज प्रवच्छाज स्वाहा नमः किंकुशराज क्षीणाज स्वाहा नमः कवर्धनेज बलस्तेज स्वाहा नमो गोष्ठ्याज गृह्याज स्वाहा नमः स्थल्प्याज गेह्याज स्वाहा नमः काट्याज परेष्ठाज स्वाहा नमो खदयाज मेह्याज स्वाहा नमः पाकोंसद्याज रस्याज स्वाहा नमः शुष्क्याज अर्क्याज स्वाहा नमो लोप्याज लप्याज स्वाहा नमो ऊर्व्याज शूर्म्याज स्वाहा नमः पन्याटमन्न हृद्याज स्वाहा नमो विक्रमाणाजाभिघ्नतेज स्वाहा नमः अक्षयतेज प्रक्षयतेज स्वाहा नमो वक्रिकेभ्यो देवानागुणदयेभ्यः स्वाहा नमो क्षीणकेभ्यो देवानागुणदयेभ्यः स्वाहा नमो जिन्नत्केभ्यो देवानागुणदयेभ्यः स्वाहा नमः अनिर्हतेभ्यो देवानागुणदयेभ्यः स्वाहा नमः अमीवत्केभ्यो देवानागुणदयेभ्यः स्वाहा श्रापयन्धस्पते दरिद्रण्यर्लोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां सुनावतु स्वाहा यादेर्दुशिवातनो शिवाश्वाभेषजि शिवारुद्रस्य भेषजि यद्यानामृदेवसे स्वाहा इमागो रुद्राय तपसे कवर्तिने क्षेद्वीरा प्रभरामहे मतिं यथा न शमसत्पदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननाथरक्तस्वाहा मृडानोर्द्रोद्रोमेष्कुधि क्षेद्वीराय नमसा विधेमदे यच्छन्दयो शमनरायजे पिता तदस्या मतवर्धप्रणीतौ स्वाहा मानो महान्तमतमानोर्भगं मानवक्षन्तमतमानमुक्षितं मानो वधे पितरं मोदमातरं प्रियामानस्तन्वारुद्रैर्हस्ताः मानस्तोकेतनयमान् आयुषमानो घोषमानो श्रीश्रीर्जः वीरान्मानोर्द्रभामितो वीरहविस्पन्दोन्मधावधेमदे स्वाहा आरात्ये गोघ्नवतपूरुषघ्ने क्षैद्वीरास्नमस्मेदस्तु रक्षातनोधिदेव ब्रोख्यधादन शरमयस्तुवरः स्वाहा तुहि श्रुतङ्गत्व संयुमानं मृगन्नभेवहस्तमुग्रं मृडाचरित्रैर्द्रस्तवानो अन्यन्देस्पन्नबन्धुसेन स्वाहा परिणो रुद्रस्य हेतुर्वणक्यबलत्वेषधर्मद्रघायोः अवस्त्रामघवद्भ्यश्च न श्रुमेढ्यस्तोगाधनयामणि स्वाहा मीढुष्टमशपदमशुभाणः भव परमे वृक्षायुधन्निधाय कृत्तिमसान् आचरवणाकम्बे प्रदाकहि स्वाहा विकिरितविलोहि नमस्ते अस्तु भगवः यास्ते सहस्रगुण हेतुयोन्यमत्पन्नमुकुन्दा स्वाहा सहस्रान्नः सदा बाहुवस्तव हेतयः तासामीशो न भगवः पराजीनामघावति स्वाहा सहस्रान्नः सुसोयर्दाद्भूम्यां
तेषां सहस्रयोजने धन्माधर्मः स्वाहा अस्मिन् हत्यन्नवेन्द्रिक्षे भवाधि तेषां सहस्रयोजने धन्माधर्मः स्वाहा नीलग्रीवाश्चितिकण्ठा श्रवादः क्षमाचराः तेषां सहस्रयोजने धन्माधर्मः स्वाहा नीलग्रीवाश्चितिकण्ठा विलगोरुद्रापश्यताः तेषां सहस्रयोजने धन्माधर्मः स्वाहा ये वृक्षे सत्पिञ्जरानीलग्रीवाविलोहिताः तेषां सहस्रयोजने धन्माधर्मः स्वाहा ये भूतानामसुपदयोभिषेखासः कवर्तिनः तेषां सहस्रयोजने धन्माधर्मः स्वाहा ये अन्येषु विद्यन्ते पात्रेषु पुतोजनानो तेषां सहस्रयोजने धन्माधर्मः स्वाहा ये पदाम्बदरक्षय ऐलप्रदायुधः तेषां सहस्रयोजने धन्माधर्मः स्वाहा ये तीर्थानि प्रचलन्तु शकावन्दोनशङ्किनः तेषां सहस्रयोजने धन्माधर्मः स्वाहा य एतावन्दश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषां सहस्रयोजने धन्माधर्मः स्वाहा अमोर्त्रेभ्यो ये सूयां येषामन्नमशवस्तेभ्यो दशप्रातीर्दशदक्षिणादशप्रतीचीर्दशोर्धास्तेभ्यो नमस्ते नामणीन्द्रते निष्मोश्च नोद्देष्टं भोजम्भेदामि स्वाहा अमोर्द्रेभ्यो येऽन्तरिक्षे येषां वा देशपस्तेभ्यो दशप्रातीर्दशदक्षिणादशप्रतीचीर्दशोदि चीर्दशोर्धास्तेभ्यो नमस्ते नामणीन्द्रते निष्मोश्च नोद्देष्टं भोजम्भेदामि स्वाहा अमोर्द्रेभ्यो ये दिव्येषां वर्षमशवस्तेभ्यो दशप्रातीर्दशदक्षिणादशप्रतीचीर्दशोदि चीर्दशोर्धास्तेभ्यो नमस्ते नामणीन्द्रे निष्माश्चनोदेष्टं भोजम्भेदामि स्वाहा त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिबन्धनान् मृत्योर्मुक्षीमामृतः स्वाहा यो रुद्रोऽग्नव्योऽप्स्योषधीषु यो रुद्रा विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु स्वाहा एते सहस्रमयितं बाधा मृत्योमर्चाय हन्तवे तानि यज्ञस्य मायया सर्वाणमयजामहे मृत्यवे स्वाहा स्वाहा प्राणानां ग्रन्थिरसिरुद्रो माविशान्तकः तेनान्नेनाप्यायस्व अमोर्द्राय विष्णुमे मृत्युर्मे बाहि स्वाहा सदाशिवो यजमानस्य सर्वापमृत्युर्नश्यत्यायुर्वर्धतां दीर्घमायुः आदित्यात्मने श्रीरुद्राय इदन्न मम अग्निहोत्रात्मने हृदयाधर्मः दृशपूर्णमासात्मने दृढे स्वाहा चातुर्मासात्मने जिघाय वसुडु निरुडभुङ्गात्मने कवचाहिं ज्योतिष्ठमात्मने नेत्रतयाय वसुडु सर्वज्ञकर्तात्मने हस्ताय हडु भूर्भुवस्तुरन्तिग्विमोकः ध्यानं शान्तं पद्मासनस्थो शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशोभेदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयोहतवहं शाङ्कुशं मामभागे नानालङ्कारयुक्तं स्फटिकमनिभं पार्वतीशं नमामि अनेन रुद्रहवनेन भगवान् सर्वात्मकः इति तन्त्रीयज्ञेषु सुप्रीनाथो यज्ञेश्वरार्पणमस्तु यजमानस्य श्रीगङ्गाभ्रमराम्बा समेत मल्लिकार्जुनस्वामिदेवता सम्पूर्णानुग्रहप्रसादसिद्धिरस्तु पूर्वोक्तेवं विशेषिष्ठायां शुभदिशो पूर्वसङ्कल्पप्रकारेण अपमृत्युगण्डदोषव्याधिपीडानिवारणार्थम् आयुगण्डदुर्दोषनिवारणार्थं महामृत्युञ्जयदेवतानुग्रहप्रसादेन మృత్యుంజయహవనాఖ్యం కర్మ కరిష్యే. మీరందరూ కూడా వరుసగా ఒక్కొక్కరుగా లేచి వచ్చేసి ఆ నవధాన్యాలు 3 సార్లుగా ఓం నమ శివాయ అనుకుంటూ అందులో వేసేసి మళ్ళీ కూర్చోండి. ముందు మీరు వేయండి, మీరు వేసిన తర్వాత వాళ్ళు వేస్తారు. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ చేతిలో తీసుకోండి. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ చేతిలోకి తీసుకోండి. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సైడ్కి రండి, కెమెరా కట్టడం రాకుండా సైడ్ నుంచి చూడండి. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ ఓం శుభ ఓం హోం ఓం జుం ఓం సహ ఓం భోర్భువస్సు వస్త్రేంబకం విజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకవందనాద్యోరక్షిమామృత స్వాహ. ఓం భూ ఓం భువ
ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनान् मृत्योर्मुक्षीमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा ओम भोर्भवस्वस्त्रीं गमदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकबन्धनात्योरक्षमां स्वाहा ओम भोः ओम भवः ओम स्वाहा ओम हौम ओम जुम ओम सहा
ओं भूर्भुवस्सु वस्त्रेम्बकं वदामहे सुगन्धिं पुष्टिवर्धनं यजमानस्य मृत्योर्मा पालय पालय रोगान् मोचय मोचय आयुर्वर्धय वर्धय अपमृत्युभयन्नाशय नाशय दीर्घायुष्पन्दं गुरु गुरु उर्वारको बन्धनान् मृत्योर्मुक्षीमामृतातो सहजों ॐ स्वः भुवः भूः ॐ स्वाहा ओं भूः ॐ भुवः ॐ स्वः ॐ हौं ॐ जुं ॐ सः ओं भूर्भुवस्सु वस्त्रेम्बकं वदामहे सुगन्धिं पुष्टिवर्धनं यजमानस्य मृत्योर्मा पालय पालय रोगान् मोचय मोचय आयुर्वर्धय वर्धय अपमृत्युभयन्नाशय नाशय दीर्घ आयुष्मन्तं गुरु गुरु उर्वार्गो बन्धनान् मृत्योर्मुक्षीमामृतातो सहजों ॐ स्वः भुवः भूः ॐ स्वाहा ॐ भूः ॐ भुवः ॐ स्वः ॐ हौं ॐ जुं ॐ सः ओं भूर्भुवस्सु वस्त्रेम्बकं वदामहे सुगन्धिं पुष्टिवर्धनं यजमानस्य मृत्योर्मा पालय पालय रोगान् मोचय मोचय आयुर्वर्धय वर्धय अपमृत्युभयन्नाशय नाशय दीर्घ आयुष्मन्तं गुरु गुरु उर्वार्गो बन्धनान् मृत्योर्मुक्षीमामृतातो सहजों ॐ स्वः भुवः भूः ॐ स्वाहा महामृत्युञ्जयाय इदन्नमः अनेन महामृत्युञ्जयहवनेन भगवान् सर्वात्मकः यत् फलं श्रीविघ्नेश्वर सुप्रीनाथो विघ्नेश्वरार्पणमस्तु महामृत्युञ्जयदेवता सुप्रीता सुप्रसन्ना वरदा भवन्तु यजमानस्य महामृत्युञ्जय देवता सम्पूर्णानुग्रहप्रसादेन यजमानस्य शरीर आरोग्यता बलसिद्धिरस्तु नहनानिभिः सर्गस्पर्श्याग्नो प्रहर्दे रुद्राय अञ्जराय नोमावस्तुस्यास्य कर्मणः होम प्रतिष्ठासिद्ध्यर्थं मृत्तिकामहादयादिहोमं करिष्ये प्रजादिब्रह्म विसर्जनान्ते ॐ जित्तं च स्वाहा जित्तादं नोमादित्यश्च स्वाहा जित्तादमागोदं च स्वाहा आगोदायमागोदिश्च स्वाहा आगोत्यान्माविज्ञानं च स्वाहा विज्ञानायन्मा विज्ञानं च स्वाहा विज्ञानायन्मा मनश्च स्वाहा मनसेदन्मा शक्पुरेश्च स्वाहा शक्कर्यान्मा बृहच्च स्वाहा बृहैतन्मा पूर्णमाश्च स्वाहा पूर्णमाशयन्मा दर्शश्च स्वाहा दर्शयन्मा रथन्द्रं च स्वाहा रथन्द्रायन्मा प्रजापतिर्जयान्द्राय विष्णे प्राच्यग्रहणाजेशतस्मै भस्मनन्द सर्वासर्गसहि हव्यो भव स्वाहा प्रजापतये नमः अग्निर्भूतानामसु तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यामरुधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा अग्निर्भूतानामवेदं नोमाइन्द्रो ज्येष्ठानामसु तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यामरुधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा इन्द्र ज्येष्ठानामसु नोमा यमः पृथिव्याद्र तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा यमाय पृथिव्यानामधुदेदं नोमा वायुरन्तरिक्षस्याद्र तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मर्मणस्यां देवो त्यागस्वाहा वायवेन्द्रक्षस्याधृतेदं नोमा सूर्यो दिवोधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मर्मणस्यां देवो त्यागस्वाहा सूर्याय दिवोधिवतेदं नोमा चन्द्रमा नक्षत्राणामधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा चन्द्रमसः नक्षत्राणामधिवतेदं नोमा बृहस्पतिर्ब्रह्मणोधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा बृहस्पतये ब्रह्मणोधिवतेदं नोमा मित्रसत्यानामधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा मित्राय सत्यानामधिवतेदं नोमा वरुणो वामधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा वरुणायापामधिपतैदं नोमा समुद्रस्रोत्यानामधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा समुद्राय श्रोत्यानामधिपतैदं नोमा नकुसाम्राज्यानामधिव तन्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा अन्नाय साम्राज्यानामधिपतैदं नोमा सोमवोषधीनामधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा सोमायोषधीनामधिपतैदं नोमा सविता प्रसवानामधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा सवित्रे प्रसवानामधिपतैदं नोमा रुद्रः पशूनामधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे माशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा रुद्राय पशूनामधिपतैदं नोमा द्रष्टारूपानामधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा त्वष्टे रूपानामधिपतैदं नोमा विष्णुः पर्वतानामधिव तस्मात् तस्मिन् ब्रह्मणस्मिन् गत्रे श्यामाशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा विष्णवे पर्वतानामधिपतैदं नोमा मरुतो गणानामधिपतयस्ते मामन् तस्मिन् ब्रह्मणस्मिन् गत्रे माशि ह्यस्यां पुरोधायामस्मिन् कर्मणस्यां देवो त्यागस्वाहा मरुभ्यः गणानामधिपतिभ्येदं नोमार्दाशार्दामाग्निर्गन्धर्वस्य ऊर्जो नामसिं नक्षत्रमावदा इदं ब्रह्मक्षत्रमानुस्मै स्वाहा आर्दादाहेर्दाम्यग्नेन्धर्वणमदां स्वाहा ओषधेभ्यो तुर्भ्यो ऊर्भेदं नोमा सगुहितवत्सामा सूर्यो गन्धर्वस्य शमरीतयो तरसा आयुवो नामसिं ब्रह्मक्षत्रमावदा इदं ब्रह्मक्षत्रमानुस्मै स्वाहा सगुहितास्लाम्ने सूर्याय गन्धर्वणदां स्वाहा मरीचिभ्यभ्यर्भ्याभ्येदं नोमा सुषुम्न सूर्यरश्मिश्चन्द्रमा गन्धर्वस्य नक्षत्रान्यतरसो बेकुरयो नाम स इदं ब्रह्मक्षत्रमा तदा इदं ब्रह्मक्षत्रमानुस्मै स्वाहा सुषुम्नाय सूर्यरश्मे चन्द्रमसे गन्धर्वाणमदां स्वाहा नक्षत्रेभ्यो प्रभे बेकुर्भेदं नुमा भुज्युसुपर्णो यज्ञो गन्धर्वस्य दक्षिणा प्रशस्तमानामस इदं ब्रह्मक्षत्रमावदा इदं ब्रह्मक्षत्रमानुस्मै स्वाहा भुज्यवे सुपर्णा यज्ञा गन्धर्वाणमदाभ्य स्वाहा दक्षिणाभ्यो प्रभ्यत्वाभेदं नुमा प्रजापतिर्विश्वकर्मा मनो गन्धर्वस्य रक्षामान्यप्तरसो वह्नयो नामस इदं ब्रह्मक्षत्रमावदा
इदं ब्रह्म कृतमान्नस्मै स्वाहा प्रजापतये विश्वगणेभ्यः स्वाहा रक्षामेभ्योऽप्तुर्भ्यो वन्यभ्यो नमः ईश्वरो विश्वविजावातो गन्धर्वस्तस्यापोऽप्तरसो मुदानामसैदं ब्रह्म कृतमावदा इदं ब्रह्म कृतमान्नस्मै स्वाहा ईश्वराय विश्वसे वादाय गन्धर्वान्मदाभ्यः स्वाहा अभ्योऽप्तुर्भ्यो मुदाभ्यो नमः भुवनस्य पदे यस्य त उपरिग्रहा यदा गुरु ब्रह्मणेस्मै क्षत्राय महिषनो राष्ट्राजानुगो राष्ट्रपोषको सुवीर्यको संवत्सरेणागस्वस्तिक स्वाहा भुवनस्य पतय इदं नमः परमेश्वरमूर्तिर्गन्धर्वस्तस्य विश्वमप्सरसो भुवो नाम सैदं ब्रह्म क्षत्रमावदाय ब्रह्म क्षत्रमान्नस्मै स्वाहा परमेश्वरेण अधिपतये मृत्युवै गन्धर्वान्मदाभ्यः स्वाहा विश्वस्मात्सुर्भुभूभ्येतं नमः शुचित सुभद्रभद्रकृतप्रवान् पत्युन्यो गन्धर्वस्तस्य विद्युतोऽप्तरसो रुचो नाम सैदं ब्रह्म क्षत्रमावदा इदं ब्रह्म क्षत्रमान्नस्मै स्वाहा सुक्षितये सुभूतये भद्रकृते सुहृदये पत्युन्याय गन्धर्वान्मदाभ्यः स्वाहा विद्युद्भ्योऽप्तरभ्योर्भेदं नमः दूरे हे द्रव्योप्तुर्गन्धर्वस्तस्य प्रजाप्सरसोभिर्भो नाम सैदं ब्रह्म क्षत्रमावदा इदं ब्रह्म क्षत्रमान्नस्मै स्वाहा दूरे हे दये मुण्या गन्धर्वान्मदाभ्यः स्वाहा प्रजाभ्योऽप्तुरभ्यो भीरुभ्येदं नमः जारकमणकाशी कामो गन्धर्वस्तस्याधयोऽप्तरसोचयं दीर्नाम सैदं ब्रह्म क्षत्रमावदा इदं ब्रह्म क्षत्रमान्नस्मै स्वाहा चारवै कृपणकाशिने कामाय गन्धर्वान्मदाभ्यः स्वाहा आदिभ्योऽप्तुरभ्यः शोचिन्दीभ्येदं नमः सनो भुवनस्य पदे यस्य त उपरिग्रहा हिदा उरुब्रह्मणेस्मै क्षत्राय महिषर्मयश्च स्वाहा भुवनस्य पदये ब्रह्मण इदं नमः प्रजापतिं मनसा ध्यायन् स्वाहा भूस्वाहा यदस्य कर्मणो तिरिर्जन्यद्वान्यो निमहाकरो अग्निष्टस्वष्टकृद्विद्वान् सर्वज्ञस्वष्टकुसुङ्करो स्वाहा अग्ने स्विष्टकृते इदं नमः शम्यापोह्या मध्यमवर्धिं विसृजेत् युगपतितुरो विसृजेदाघारसमितो प्रहृत्यादनुभेदं नमः परिधीनभ्रमन्द्रिया सर्गस्रावेनाभिजुहोदे वसुभ्योर्द्रेभ्यादित्येभ्यः सर्गस्रावभागेभ्येदं नमः अस्मिन् कृते होमकर्मणि अनाज्ञात् प्राचित्तमनं करिष्ये ओम अनाज्ञातं यदाज्ञातं यज्ञस्य कृतेमिथो आज्ञे तदस्य कल्पयत्तमो हि वेत्त यथा स्वाहा आज्ञेतं नमः पुरुषमितो यज्ञो यज्ञपुरुषमितः आज्ञस्य कल्पयत्तुं वेत्त यथा स्वाहा आज्ञेतं नमः यत्पाकत्रामणथा देवदक्षाने यज्ञस्मृतादः अग्निष्टद्धोदा कर्तव्य विद्विजानन्दिष्टो देवांशाधिस्वाहा आज्ञेतं नमः तन्नो नेमस्य विद्वान् देवस्य हेडो व्याधिष्ठाः यजुष्टो मन्यतमसोजुषानो विश्वाद्वेषागुं सुब्रह्मभ्यस्य स्वाहा अग्निवर्णाभ्यादं नमः आभिर्गीर्भिर्यदो नमो नमाप्याह्य वर्धमानः यदा स्तोत्रभ्यो महिमोत्तरजाज्भूष्टवादोदयस्याम स्वाहा इंद्राय हरिवदैदं नोमायदं विश्वदुर्गमय त्रेधान्यदधे पदं समो नमस्य बागुंधरे स्वाहा विष्णुमेदं नोमा त्र्यम्बकमजामहे सुगन्धिं पुष्टिवर्धनं रुवारुगवन्दनार्त्योरुक्षिमामदा स्वाहा त्र्यम्बकायदं नोमायत् विद्वागुंसहरिद्वागुंसो मुग्धाः कुर्वन् ऋयद्विजः अग्निर्मादस्मादेन श्रद्धा देवी च वञ्चिता स्वाहा अग्ने श्रद्धा देव्यादं नोमा स्कान्योपद्वीमस्कारिभो विभागाः स्कन्नेमा श्राभूना स्कन्नो यज्ञः प्रजनयितो स्कान्निप्राजन्ना स्कन्नाद्य देवशाः स्कन्नात्रेमहि स्वाहा स्कन्नाद्भ्यो देवताभ्येदं नमः यन्मात्मनो मिन्दाभूदग्यत्पुनराः जातवेदावचर्जन स्वाहा मिन्दाभ्यो देवताभ्येदं नमः पुनरग्निश्चक्षुर्दात्मनरेन्द्रो बृहस्पतिः पुनर्मेश्वराञ्चक्रहत्तमक्षो स्वाहा अग्नेन्द्रबृहस्पत्यश्वेभ्येदं नमः पुनस्तादित्या रुद्रामसवः समिन्धतां पुनर्ब्रह्माणो वसनेधु यज्ञैः घृतेन त्वन्दनोऽभ्यस्व सत्यास्तु यजमानस्य कामः स्वाहा अग्ने वसनेधाय नमः भू स्वाहा अग्ने नमः भू स्वाहा वायुवेदं नमः स्वस्वाहा सूर्याय नमः भूर्भुवस्व स्वाहा प्रजापतयेदं नमः एतत् होमसात्पुण्यार्थं पूर्णाहुतिं होष्यामि द्वादशगृहेनाज्येन शुचं पूरयित्वा 1 2 3 4 5 6 7 8 9 10 11 12 లేచి నిలబడండి అందరూ ओम सप्तदेग्ने समिधः सप्तजित्वा सप्तऋषयः सप्तधामप्रियाणि सप्तहोत्रा सप्तधात्मा यजन्ति सप्तयोनिरावृणस्वा घृतेन स्वाहा अग्नये सप्तवद इदं नमः ओम पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ओम वसोर्धाराञ्जुहोति वसोर्मेधारा सदिति वा एषा हूयते भृतस्य वा एन मेषा धारामस्मिन् लोके बिन्दुमानोपतिष्ठत आज्येन जुहोति तेजो वा आज्यम् तेजो वसोर्धारा तेजसेवास्मै तेजो वरुन्धेथो कामामै वसोर्धारा कामानेवावरुन्धेयं कामयेत प्राणानस्यान्नाद्यं